ॐ शरमचन्दनचर्चितो जलवपो शुक्लाम्बरमल्लिका मालालङ्कृतकुण्डला परिविलसन्मुक्तावलीशोभिता सर्वज्ञाननिदानपुस्तकधरा रुद्राक्षमालाकरा वाग्देवी वदनाम्बुजे वसतु मे त्रैलोक्यमाता चिरम् मुखं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् नमो भगवते तस्मै व्यासायामिततेजसे यस्य प्रसादात् गच्छामि नारायणकथामिमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अथ भाद्रपद शुक्ल एकादशी कथा। युधिष्ठिर उवाच नवस्यस्य शिते पक्षे किं नाम एकादशी भवेत् को देवा को विदिस्तस्य किं पुण्य च वदस्व नः। श्रीकृष्ण उवाच कथयामि महापुण्यं स्वर्गमोक्षे प्रदायिनीं वामनैकादशीं राजन् सर्वपापहरं परम् इमामेव जयन्त्यख्यं प्राहुरेकादशी नृपः तस्य श्रवणमात्रेण सर्वपापोक्षयो भवेत् वाजपेयफलं प्रोक्तं न परतरं नृणां पापिनां पापशमनं जयति व्रतमुत्तमम् न परतरा राजन् न वै मोक्षे प्रदायिनी एतस्मात् कारणाद् राजन् कर्तव्या गतिमिच्छतः वैष्णवैर्मो भक्तस्तु मनुर्जैर्मत्परायणैर्मवश्ये वामनो यस्तु पूजितस्ते जगत्त्रयम् पूजितं नात्र सन्देहस्ते यन्ति हरिसन्निधिं वामन पूजितो येन कमलैकमलेक्षणः नवस्यस्य शिते पक्षे जयन्ते एकादशी दिनं तेनार्चितं जगत् सर्वं त्रयोदेवा सनातना एतस्मात् कारणाद् राजन् कर्तव्यो हरिवासर अस्मिन् कीर्ते न कर्तव्यं किञ्चिदस्ति जगत्त्रयः अस्यां परसुक्तो भगवान् नित्यं परिवर्तनं तस्मादेनं जनाः सर्वे वदन्ति परिवर्तिनीम्। युधिष्ठिर उवाच संशयोऽस्ति महान् मह्यं श्रूयतां तं जनार्दनः कथं सुप्तोऽसि देवेशं कथं यस्सङ्गवर्तनम् किमर्थं देवदेवेशं बलिबद्धस्तया सुराः सन्तुष्टा पृथिवीर्देवा किम कुर्वन् जनार्दनः कोविदे किं व्रतं चैव चातुर्मास्य उपासतं त्वयि सुप्त जगन्नाथं किं कुर्वन्ति जना प्रभो एतद्विस्तरतो ब्रूहि संशयं हर मे प्रभो। श्रीकृष्ण उवाच सूर्यतां राजशार्दूल कथं पापहरं परं बलीयै दानवै पूर्वम् आसीत् त्रेतायुगे नृपः अपूजयत्वं नित्यं मद्भक्तो मत्परायण जपस्तु विविधैः सूक्तैर्यजते मां स नित्यशः द्विजानां पूजको नित्यं यज्ञकर्म कृताशया परत्वेन्द्रकृतद्वेषी देवलोकमजीजयेत् मद्दत्तमिन्द्रलोकं वै जितं तेन महात्मना विलोक्यं च तत्सर्वे देवा संहत्य मन्त्रयन् सर्वे मिलित्वा गन्तव्यं देवं विज्ञापितुं प्रभुं ततश्च देवऋषिभिः साकमिन्द्रो गतः प्रभुं शिरसां ह्यवनिं गत्वा स्तुत इन्द्रेण सूक्तिभिः गुरूणां निजरैः सार्धं बहुधा पूजितोऽहम् ततो वामनरूपेण ह्यवतीर्णश्च पञ्चमे अत्युग्ररूपेण तदा सर्वब्रह्माण्डरूपिणः बालकेन जितशो वै सत्यमालम्ब्य स्थितम्। युधिष्ठिर उवाच त्वया वामनरूपेण श्वशुरश्च जितः कथम् एतत् कथय देवेश मह्यं भक्ताय विस्तरात्। श्रीकृष्ण उवाच मया बालेन स बले प्राचितो वटरूपिणा पदत्रयमितां भूमि
देहि मे भुवनत्रयं दत्तं भवते राजन्नत्रं कार्यविचारणा इत्युक्तश्च मया राजा दत्तवात्रिपदं भुवं संकल्पमात्रद्वं बिरुधे देयस्त्रविक्रम परं पुरलोके तु कृतौ पादौ भुवलोके तु जाननि सुरलोके तु कटिम्न्यस्य महर्लोके तथोदरम् जनलोके तु हृदयं तपोलोके च कंटकम् सत्यलोके मुखं स्थाप्य उत्तमांगं तदूर्धतः चन्द्रसूर्यग्रहश्चैव भगणो योगसंयुतः चन्द्राश्चैव तथा देवा नागा शेषादया परः तुवन्तो वेदसम्भूतैः सूक्तश्च विविधैस्तुमन् करे गृहीत्वतो बलिमपूर्वं वचनं तदा एकेन पूरिता पृथ्वी द्वितीयेन त्रिविष्टपम् तृतीयस्य तु पादस्य स्थानं देहि ममानघ एवमुक्ते मया स्वपि मस्तकं दत्तवान् बलिः ततो वै मस्तके वैकं पदं दत्तं मया तदा क्षिप्तो रसतले राजन् दानवो मम पूजकः विनयावनतं दृष्ट्वा प्रसन्नोऽस्मि जनार्दन बले वसामि सन्ततं सन्निधौ तव मानदः इत्यवोचं महाभागं बलिं वैरोचनं ततः नवस्य शुक्लपक्षे तु परिवर्तिनिवासरे ममैका तत्र मूर्तिश्च बलिमाश्रित्य तिष्ठति द्वितीया शशपृष्ठं वै क्षीराब्धिसागरोत्तमे सुप्यप्तेत ऋषिकेशो यावच्चायाति कार्तिकेः तावद्भवति तत्पुण्यं सर्वपुण्योत्तमोत्तमम् एतस्मात् कारणाद् राजन् कर्तव्या च प्रयत्नतः एकादशी महापुण्या पवित्रा पापहारिणी अस्य परशुप्त भगवान् नित्यङ्गा परिवर्तनम् एतस्य पूजयेद्देवं त्रैलोक्यस्य पितामहम् दधिदानं प्रकर्तव्यं रौप्यतण्डुलसंयुतं रात्रौ जागरणं कृत्वा मुक्तो भवति मानवः एवं ये कुरुते राजन् एकादश्यं व्रतं शुभं सर्वपापहरं चैव भुक्तिमुक्तिप्रदायकम् सदैव लोकसम्प्राप्ये भ्राजते चन्द्रमा यथा तावत् स भ्राजते तत्र यावत् चन्द्रदिवाकरौ शृणुयाच्चैव यो मर्ते कथं पापहरं परम् अश्वमेधसहस्रस्य फलं प्राप्नोति मानव इति श्री भविष्योत्तरपुराणे श्रीकृष्णार्जुन संवादे भाद्रपद शुक्ल परिवर्तिनी नाम एकादशी महात्म्यं सम्पूर्णम्। ओम उपनयतु मंगलं वाय सकल जगन्मंगलालय श्रीमन् दिनकर किरण निवोदिता नवनलिनीदल निवेक्षण कृष्ण तत्रैव गंगा यमुना च तत्र गोदावरी सिंधु सरस्वती च तीर्थानि सर्वाणि वसन्ति तत्र यत्राच्युतोदार कथा प्रसंगा काले वर्षतु पर्जन्या पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्रह्मणा सन्तु निर्भया अपुत्रा पुत्रिण सन्तु पुत्रिण सन्तु पौत्रिण निर्धना सदना सन्तु जीवन्तु शरदां शतम् यं ब्रह्म वरुणेन्द्र रुद्रमरुता स्तुन्वन्ति दिव्यैस्तवैर्वेदैः सङ्गपदकर्मोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तं न विदुषुरसुरगणा देवाय तस्मै नमः।